अरिहन्ताणं नमो सौवसिद्धाणं नमो सौवायिर्याणं नमो सौव उवज्झायाणं नमो लोये सौवसाहोणम्। ॐ ह्रीं सम्यक् दर्शनाय नमः। ॐ ह्रीं सम्यक् ज्ञानाय नमः। ॐ ह्रीं सम्यक् चारित्राय नमः। ॐ नमो अर्हद्भ्यः ईशेभ्यः। ॐ सिद्धेभ्य नमो नमः। ॐ नमः सर्वसूरिभ्यः उपाध्यायेभ्य ॐ नमः। ॐ नमः सर्वसाधुभ्यः सत्त्वदृष्टिभ्य ॐ नमः। ॐ नमः शुद्धबोधेभ्यश्चारित्रेभ्य नमो नमः। श्रेयसेस्तु श्रियस्त्वेतादर्हदाद्यष्टकं शुभं स्थानेष्वष्टसुविन्यस्तं पृथग्बीजासमन्वितम्। आद्यं पदं शिरो रक्षेत् परं रक्षतु पालकम्। तृतीयं नयनं रक्षेत् तुर्यं रक्षतु नासिकाम्। पञ्चमं तु मुखं रक्षेत् षष्ठं रक्षतु कण्ठकम्। नाभ्यं तं सप्तमं रक्षेत् पादान्तां चाष्टमं पुनः। अद्यन्ताक्षरसंलक्ष्यामक्षरं स्थापयत्सितम्। अग्निज्वाला सदृज्ञाना बिन्दुरेखा समन्वितम्। अग्निज्वाला समाक्रान्ता मनोमलविशोधनम्। देदीप्यमानं हृत्पद्मे तत्पदं नौमि निर्मलम्। पूर्वं प्रणवतः सान्ता सरेफो द्वित्रिपञ्चशान्। सप्ताष्टादश सूर्याङ्कान् श्रितो बिन्दुस्वरान् पृथक्। पूजनामादक्षरास्तु पञ्चदर्शनबोधनम्। चारित्रेभ्यो नमो मध्ये ह्रीं सान्तसमलं कृतम्। ॐ ह्रां ह्रीं ह्रूं ह्रूं ह्रें ह्रैं ह्रौं ह्रः अस्यावुसा सम्यक् दर्शनज्ञानचारित्रेभ्यो ह्रीं नमः। मम दुरितग्रहव्याधिविघ्नोपद्रवशान्तिं कुरु कुरु वषट् स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रूं ह्रें ह्रैं ह्रौं ह्रः अस्यावुसा सम्यक् दर्शनज्ञानचारित्रेभ्यो ह्रीं नमः। मम दुरितग्रहव्याधिविघ्नोपद्रवशान्तिं कुरु कुरु वषट् स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रूं ह्रें ह्रैं ह्रौं ह्रः अस्यावुसा सम्यक् दर्शनज्ञानचारित्रेभ्यो ह्रीं नमः। मम दुरितग्रहव्याधिविघ्नोपद्रवशान्तिं कुरु कुरु वषट् स्वाहा। आराधकशुभफलदो नवबीजाक्षरयुतः स्तुतः सिद्धाः। अष्टादश शुद्धाक्षरमन्त्रोऽयं जाप्य एव वरभक्त्याः। जम्बूरक्षधरो द्वीपः क्षारो दधिः समावृतः। अर्हदाद्यष्टकैरष्टाकाष्ठाधीष्टैरलङ्कृतः। तन्मध्ये सङ्गतो मेरुकूटलक्षैरलङ्कृतः। उच्चैरुच्चैस्तरस्तारा तारामण्डलमण्डितः। तस्योपरि सकारान्तां बीजमध्यास्तसर्वगं। नमामि चार्हतो बीजं ललाटस्थं निरञ्जनम्। अक्षयं निर्मलं शान्तं बहुलं जाड्यतोज्झितं। निरीहं निरहङ्कारं सारं सारतरं घनम्। अनुद्धतं शुभं स्वीतं सात्विकं राजसम्मतं। तामसं विरसं बुद्धं तैजसं शर्वरीसमम्। साकारं च निराकारं सरसं विरसं परं। परापरं परातीतं परं परपरापरम्। एकवर्णं द्विवर्णं च त्रिवर्णं तुर्यवर्णकम्।
पञ्चवर्णं महावर्णं सपरं परमं महत् सकलं निष्कलं तुष्टं निवृत्तं भ्रान्तिवर्जितं निरञ्जनं निराकाङ्क्षं निर्लेपं निरुपद्रवं ब्रह्माण्डमीश्वरं बुद्धं शुद्धं सिद्धं हितं गुरुं ज्योतिरूपं महादेवं लोकालोकप्रकाशकम् अर्हदाख्यः सवर्णान्तः सरेफो बिन्दुमण्डितः तुर्यस्वरसमायुक्तो महानादः समन्वितः अस्मिन् बीजे स्थिताः सर्वे वृषभाद्याजिनोत्तमाः वर्णैर्नीर्जैर्निजैर्युक्ता ध्यातव्यात्रस्तसङ्गताः नादश्चन्द्रसमाकारो बिन्दुर्नीलसमप्रभाः कलारुणसमासान्तः सर्णाभः सर्वतोमुखः शिरस्सल्लीन ईकारो विनीलो वर्णितस्मृतः वर्णानुसारि सल्लीनं तीर्थक्रन्मण्डलं नमः चन्द्रप्रभपुष्पदन्तौ नादस्थितिसमाश्रितौ बिन्दुमध्यगतौ नेमि सूरतौ जिनसत्तमौ पद्मप्रभवासुपूजौ कलापदमधिश्रितौ शिर ईस्थितिसल्लीनौ पार्श्वजिनोत्तमौ शेषास्तीर्थकराः सर्वे हरस्थाने नियोजिताः मायाबीजाक्षरं प्राप्ताः चतुर्विंशतिरर्हताम् गताष्टादशदोषाये सर्वापायविवर्जिताः सुखदा भव्यलोकाय ते भवन्तु जिनेश्वराः देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया चादित सर्वांगां मां हिंसन्तु पन्नगाः मां हिंसन्तु गोनसाः मां हिंसन्तु राक्षसाः मां हिंसन्तु वृश्चिकाः मां हिंसन्तु सिंहकाः मां हिंसन्तु जम्बुकाः मां हिंसन्तु गण्डकाः मां हिंसन्तु व्याघ्रकाः मां हिंसन्तु वेन्तराः मां हिंसन्तु किन्नराः मां हिंसन्तु तस्कराः मां हिंसन्तु देवताः मां हिंसन्तु खेचराः मां हिंसन्तु फालिकाः मां हिंसन्तु रेफलाः मां हिंसन्तु सूकराः मां हिंसन्तु भूमिपाः मां हिंसन्तु तोयदाः मां हिंसन्तु दुर्मनाः मां हिंसन्तु दुर्जनाः मां हिंसन्तु कुञ्जराः मां हिंसन्तु मुद्गराः मां हिंसन्तु नागिनी मां हिंसन्तु शाकिनी मां हिंसन्तु ढाकिनी मां हिंसन्तु हाकिनी मां हिंसन्तु काकिनी मां हिंसन्तु याकिनी मां हिंसन्तु राकिनी मां हिंसन्तु लाकिनी मां हिंसन्तु भेषजं मां हिंसन्तु वह्नयः मां हिंसन्तु व्याधयः मां हिंसन्तु शङ्गिणः मां हिंसन्तु पक्षिणः मां हिंसन्तु दंष्ट्रिणः मां हिंसन्तु स्थावराः मां हिंसन्तु जङ्गमाः मां हिंसन्तु ग्रामीणः मां हिंसन्तु शत्रवः। श्रीगौतमस्य या मुद्रा तस्य या भुवि लब्धयः ताभिरभ्यधिकं ज्योतिरर्हन् सर्वनिधीश्वरः पातालवासिनो देवाः देवा भूपीठवासिनः स्वस्वर्गवासिनो देवा सर्वे रक्षन्तु मामितः भवनव्यन्तरज्योतिष्कल्पेन्द्रेभ्यो नमो नमः ये श्रुतावदयो देशावदयो योगिनायकाः परमावदयः सर्वावदयो ये दिगम्बराः बुद्धिरुद्धियुता सर्वौषधिरुद्धिश्रिताश्च ये अनन्तबलरुद्धाब्दा ये तप्ततपसोन्नता प्रसर्धयञ्जो विक्रियर्दि भाजक्षेत्रर्दिसङ्गतः तपः सामर्थ्यसम्प्राप्ताः क्षीणसत्त्वमहानसः ये तेभ्यो यतिनाथेभ्यो नूतेभ्यो वासवादिभिः तीर्णजन्मार्णवेभ्यः सत्कृकृद्धिचारित्रभाग्भवै भव्येषिभ्यो भदन्तेभ्यो नमोऽभीष्टपदाप्तये श्रीह्री कीर्ति धृति लक्ष्मी गौरी चण्डी सरस्वती
जया च विजया क्लिन्ना जिता नित्या मदच्छवा कामाङ्गकामबाणा च सुनन्दानन्दमालिनी माया मायाविनी रौद्री कलाकालिकलिप्रिया एता सर्वमहादेव्यो वर्तन्ते या जगत्त्रये मह्यं सर्वा प्रयच्छन्तु कान्तिं लक्ष्मी धृतिं मती दुर्जना भूतभेताळा पिशाचामुद्गरानलः ते सर्वे उपशाम्यन्तु देवदेव प्रभावतः दिव्यो गोप्यष्पदुष्प्राप्यः ऋषीणां मण्डलस्तवः भाषितास्तीर्थनाथेन जगत्त्राणकृतो नगः रणे राजकुले वहनौ जले दुर्गे गजे हरौ श्मशाने विपिने घोरे स्मृतो रक्षति मानवम् राज्यभ्रष्टानिजं राज्यं पदं भ्रष्टानिजं पदं लक्ष्मी भ्रष्टानिजां लक्ष्मी प्राप्नुवन्ति न संशयः भार्यार्थी लभते भार्यां पुत्रार्थी लभते सुतं धनार्थी लभते वित्तं नरस्मरणमात्रतः स्वर्णे रूपे पठे कांसे लिखित्वा यस्तु पूजयेत् तस्यैवाष्टमहासिद्धिर्ग्रहे वसति शाश्वतिः भूर्जपत्रे लिखित्वेदं गलके मूर्ध्निवा भुजे धारितं सर्वदा दिव्यं सर्वभीतिविनाशम् भूतैर्प्रेतैर्ग्रहैर्यक्षैः पिशाचैर्मुद्गरैर्मलैः वातपित्तकफोद्रेकैर्मुच्यते नात्र संशयः भूर्भुवः स्वस्त्रयी पीठावर्तिनः शाश्वता जिनाः तैस्तु तैर्वन्दितैर्दृष्टैः यत्फलं तत्फलं स्मृतैः एतद्गोप्यं महास्तोत्रं न देयं यस्य कस्यचित् मिथ्यात्ववासिने देये बालहत्या पदे पदे आचाम्लादितपः कृत्वा पूजयित्वा यथा बलम् अष्टसाहस्रिको जाप्यः कार्यस्य सिद्धिहेतवे शतमष्टोत्तरं प्रातर्ये पठन्ति दिने दिने तेषां नव्यादयो देहे प्रभवन्ति च सम्पदः अष्टमासावधिर्यावत् प्रातः प्रातस्तु यः पठेत् स्तोत्रमेतन्महातेजा अर्हद्देवं स पश्यति दृष्टे सत्यार्हते बिम्बे भवे सप्तमके ध्रुवम् पदं प्राप्नोति विश्वस्तं परमानन्दनन्दितं पदं प्राप्नोति विश्वस्तं परमानन्दनन्दितं पदं प्राप्नोति विश्वस्तं परमानन्दनन्दितम् इति ऋषिमण्डलस्तोत्रम्।